श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं द्वयशीतितमः सर्गः। श्रुत्वा तं भीमनिर्वाह्निर्ह्वानं शक्राशनिसमस्वनं वीक्षमानादिश सर्वा दुद्रुवुर्वानराम्भृशं तानुवाच ततः सर्वान् हनूमान् मारुतात्मजः विषन्नवदनान्दीनां स्त्रस्तन् विद्रवतः पृथक्। कस्माद् विषन्नवदना विद्रवध्वं प्लवङ्गमाः त्यक्तयुद्ध युद्धसमुत्साहः शूरत्वं क्वनु वो गतम् पृष्ठतो न व्रजध्वं मामग्रतो यान्तमाहवे शूरैरभिजनो अनु अभिजनोपैतेर्युक्तं हि निवर्तितुम् एवमुक्ता सुसंक्रुद्धा वायुपुत्रेण धीमता शैलशृङ्गान्द्रुमान् शैव जगृहुर्हृष्टमानसाः अभिप्रेतुश्च गर्जन्तो राक्षसान् वानरर्षभाः परिवार्य हनूमन्तम् अन्वयुश्च महाहवे सतैर्वानरमुख्यैस्तु हनूमान् सर्वतो वृतः कुताशन इवाचिष्मान् अदह शत्रुवाहिनीम् सराक्षसानां कदनं चकारसु महाकपिः वृतो वानरसैन्येन कालान्तकयमुपमः सतुशोकेन चाविष्टः कोपेन महता कपिः हनूमान् रवणिरथे महतीं पापयच्छिलाम् तामापतन्तीं दृष्ट्वैव रथं सारथिना तदा विधेया श्वसमायुक्तो विधेया श्वसमावुक्तो विदूरमपवाहितः इन्द्रजितमप्राप्य रथस्थं सहसारथिं विवेशधरणीं भित्वा सा शिला व्यर्थमुद्यता पतितायं शिलायां तु व्यथिता राक्षसां चमूः निपतन्त्या च शिलया राक्षसामथिता भृशं तमद्यधावच्छतशो नदन्तः काननौकसः ते द्रुमांशमहाकाय गिरिशृङ्गानि चोद्यताः क्षिपन्दीन्द्रजितं सङ्ख्ये वानरा भीमविक्रमाः वृक्षशैलमहावर्षं विसृजन्तः प्लवङ्गमाः शत्रूणां कदनं चक्रुर्नेदुश्च विविधैः स्वनैः वानरैस्तैर्महाभीमैर्घोररूपानिशाचराः वीर्यादभिहता व्यचेष्टन्तरणक्षितौ ससैन्यमभिवीक्षात वानरार्दितमिन्द्रजित् प्रगृहीता युध क्रुद्धः परानभिमुखो ययौ सशरौगान् वसृजन् स्वसैन्येन येनाभिसंवृतः जगानकपिशार्दूलान् सुबहून् दृढविक्रमः शूलैरशनिभिः खड्गैः पट्टिशै शूलमुद्गरैः ते चाप्यनुचरांस्तस्य वानरा जग्मुराहवे सुस्कन्धविटपै शैलैः शिलाभिश्च महाबलः हनूमान् कदनं चक्रे राक्षसां भीमकर्मणां सन्निवार्य परानीकम् अब्रवीतान्वनौकसः हनूमान् सन्निवर्तध्वं
ननः साध्यमिदं बलं त्यक्त्वा प्राणान् विचेष्टन्तो रामप्रियचिकीर्षव यन्निमित्तं हि युध्यामो हतासा जनकात्मजा इममर्थं हि विज्ञाप्य रामं सुग्रीवमेव च तौ यत् प्रतिविधास्येते तत्कारिष्यामहे वयम् इत्युक्त्वा वानरश्रेष्ठो वारयन् सर्ववानरान् शनैः शनैरसन्त्रस्तः सबलसंज्ञ वर्तत तत प्रेक्ष्य हनुमन्तं व्रजन्तं यत्र राघवः सहोत्तुकामो दुष्टात्मा गतश्चैत्यं निकुम्बिलाम् अधिष्ठाय पावकं जुहवेन्द्रजित् यज्ञभूम्यां ततो गत्वा पावकस्तेन रक्षसा ऊयमान प्रज्ज्वाल होमशोणि शोणितभुक्तया भुक्तदा साक्षि पिनदोदृशे होमशोणिततर्पितः सन्ध्यागत इवादित्यः सुतीव्रोऽग्निसमुत्थितः अतेन्द्रजित् जित्राक्षस भूय भूतये तु जुहावहव्यं विधिना विधानवे दृष्ट्वा व्यतिष्ठन्त च राक्षसास्ते महासमूहेषु नयानयज्ञाः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे द्व्यशीतितमः सर्गः।